विश्वरूपा प्रसवो वदन्ति सानो मन्त्रे सुमोर्धिद्वहानाथे नर्वाकस्मारपसिष्ठदैजो अयं मुहूर्तस्मुहूर्तोऽस्तु ॐ केशवाय स्वाहा ओम गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः रत्नाभाय नमः दामोदराय नमः ओम संकर्षणाय नमः वासुदेवाय नमः मृत्युंजयाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः मधोक्षराय नमः नारसिंहाय नमः शिवाय नमः जनार्दनाय नमः ओम उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः विष्णुधनुर्षायाः ये ते भूमिभारकाः ये तेषां विरोधेन ब्रह्मकर्मसमारभे शुभांशुदयात्मजा सुरेश्वरे महोदय तपविज्ञान गंगोत्रीके भारतवर्षे भद्रकन्ये नेवलक्ष्मी भागे श्रीदेवस्य वायव्यो प्रदेशे कृष्णागोदावरीयोर्मध्यदेशे श्रीभुवनेश्वरीदेवालये ब्राह्मणः हरिहरसनिधो ब्रह्मणः दीर्घाक्षी क्षेत्रवराः कृते वैवस्वतन्त्रे गलिगे प्रथमभागे स्मृत्वा व्यावहारिकतां प्रमाणिनः स्वस्य श्रीप्रवरामसंवत्सरे दक्षिणायने हेमन्ततो पौष्यमासे शुक्लपक्षे प्रथमस्यां इन्द्रवासरे शुभनक्षत्रे शुभयोगे शुभकरणे वन्दनविशेषेण विशिष्टायां शुभर्धौ अस्मिन् देशे स्थितानां ब्राह्मणाय सर्ववर्णानां सर्वेषां भक्तजनानां च सर्वोत्कर्षान्त्यर्थं राजराष्ट्रग्रामे यजमानश्चार्य साकप्रजारकाभिवृद्ध्यर्थं नानागोत्राणां नानायजमानानाम् औनीसगोत्रोद्भवस्या गङ्गाधरावशरणाधीस्या सर्वज्ञा विदारिणाधीयायाः सर्वम्बस्या हृदयगोत्रोद्भवस्या वेङ्कटेश्वरशरणाधीस्या सर्वज्ञा पुष्पदानाधीयायाः सर्वम्बस्या प्रसोदगोत्रोद्भवस्या चक्रवाणाधीस्या सर्वज्ञा चन्द्रानाधीयायाः सर्वम्बस्या पुरुषगोत्रोद्भवस्या चन्द्रशेखरानाधीस्या सर्वज्ञा हिमाद्राधीयायाः सर्वम्बस्या वसुरगोत्रोद्भवस्या गिरिधरनाधीस्या राधिकानाधीयायाः सर्वम्बस्या गिरिधरगोत्रोद्भवस्या माधवरावनाधीस्या सर्वज्ञा माधवीनाधीयायाः सर्वम्बस्या गौतमहर्षगोत्रोद्भवस्या चन्द्रशेखरनाधीस्या सर्वज्ञा विजयलक्ष्मीनाधीयायाः सर्वम्बस्या सुवर्णसगोत्रोद्भवस्या सारङ्गाचारनाधीस्या सर्वज्ञा चन्द्रकलानाधीयायाः सर्वम्बस्या श्रीवत्सगोत्रोद्भवस्या बाबारामशरणाधीस्या सर्वज्ञा ताराबाईनाधीयायाः सर्वम्बस्या श्रीकृष्णगोत्रवती सीताकृष्णाधीवती सर्वम्बस्या भद्रगोत्रोद्भवस्या रामबन्धुर्गणाधीस्या सर्वज्ञा ललितानाधीयायाः सर्वम्बस्या पवनमहर्षगोत्रोद्भवस्या गिरीशलिङ्गनाधीस्या सर्वज्ञा विजयलक्ष्मीनाधीयायाः सर्वम्बस्या बुद्धगोत्रोद्भवस्या चन्द्ररावनाधीस्या सर्वज्ञा लक्ष्मीनाधीयायाः सर्वम्बस्या असुरगोत्रोद्भवस्या सत्यनारायणाधीस्या सर्वज्ञा श्रीशनाधीयायाः सर्वम्बस्या असुरगोत्रोद्भवस्या रवीनाधीस्या सर्वज्ञा सौजन्यानाधीयायाः सर्वम्बस्या काश्यपगोत्रवती श्यामलानामधीवती सपुत्रस्या देयनामधीस्या कर्मसगोत्रोद्भवस्या प्रशान्तनामधीस्या सर्वज्ञा तन्मयीनामधीयायाः सर्वम्बस्या कौण्डिन्यगोत्रोद्भवस्या वेणुमाधवनामधीस्या सर्वज्ञा शैलजानामधीयायाः सर्वम्बस्या येहे भगवान् कर्पागोत्रोद्भवस्या तुल्यानामधीस्या सर्वज्ञा हरितानामधीयायाः सर्वम्बस्या दिनकरगोत्रोद्भवस्या श्रीनिवासनामधीस्या सर्वज्ञा लक्ष्मीनामधीयायाः सर्वम्बस्या श्रीशैलगोत्रोद्भवस्या नागेश्वरनामधीस्या सर्वज्ञा सन्तोषानामधीयायाः सर्वम्बस्या गुरुगणगोत्रोद्भवस्या पुरुषोत्तमनामधीस्या सर्वज्ञा वीरानामधीयायाः सर्वम्बस्या चतुर्गोत्रोद्भवस्या विप्लवगणनामधीस्या सर्वज्ञा अमरजानामधीयायाः सर्वम्बस्या कौण्डिन्यगोत्रोद्भवस्या राधाकृष्णशरणामधीस्या सर्वज्ञा स्वरूपानामधीयायाः सर्वम्बस्या मुञ्जिलगोत्रोद्भवस्या इलयामधीस्या सर्वज्ञा राजेश्वरीनामधीयायाः सर्वम्बस्या आर्यगोत्रोद्भवस्या विक्रमारावणामधीस्या सर्वज्ञा रेखानामधीयायाः सर्वम्बस्या अपावगोत्रोद्भवस्या वीरुनायकनामधीस्या सर्वज्ञा रमादेवीनामधीयायाः सर्वम्बस्या वसुरगोत्रोद्भवस्या नरसयनामधीस्या सर्वज्ञा स्वरूपानामधीयायाः सर्वम्बस्या त्रिपालगोत्रोद्भवस्या प्रभाकरनामधीस्या सर्वज्ञा सरस्वतीनामधीयायाः सर्वम्बस्या वसुरगोत्रोद्भवस्या दिश्निस्नेयनामधीस्या सर्वज्ञा मृदुलानामधीयायाः सर्वम्बस्या पक्षिपालगोत्रोद्भवस्या गङ्गेनामधीस्या सर्वज्ञा सन्ध्यारागनामधीयायाः सर्वम्बस्या मृगमहर्षगोत्रोद्भवस्या सुरेन्द्रनामधीस्या सर्वज्ञा पद्मानामधीयायाः सर्वम्बस्या धारवायुगोत्रोद्भवस्या शिवकृष्णमोहनामधीस्या सर्वज्ञा सौजन्यामधीयायाः सर्वम्बस्या कौरवगोत्रोद्भवस्या वेणुगोपालनामधीस्या सर्वज्ञा प्रियाकानामधीयायाः सर्वम्बस्या
वसुरुगोत्रोद्भवस्य मोहनकृष्णामधीयस्य धर्मपत्न्या रवीनानामधीयायाः सककुटुम्बस्य शनकरगोत्रोद्भवस्य श्रीधरकृष्णामधीयस्य धर्मपत्न्या राजलक्ष्मीनामधीयायाः सककुटुम्बस्य नीलकरगोत्रोद्भवस्य सुधाकरनामधीयस्य धर्मपत्न्या विनोदादेवनामधीयायाः सककुटुम्बस्य अक्षन्तरगोत्रोद्भवस्य अनिलकुमारनामधीयस्य धर्मपत्न्या स्वप्नानामधीयायाः सककुटुम्बस्य विलुवाकरगोत्रोद्भवस्य रवीन्द्रनामधीयस्य धर्मपत्न्या श्रीरानामधीयायाः सककुटुम्बस्य विभूषितगोत्रोद्भवस्य रविकुमारनामधीयस्य धर्मपत्न्या ज्योतिनामधीयायाः सककुटुम्बस्य दरगोत्रोद्भवस्य महेन्द्ररावनामधीयस्य धर्मपत्न्या मालतीनामधीयायाः सककुटुम्बस्य वसुरुगोत्रोद्भवस्य प्रवीणकुमारनामधीयस्य धर्मपत्न्या सुजितानामधीयायाः सककुटुम्बस्य कुमारगोत्रोद्भवस्य श्रीनिवासरावनामधीयस्य धर्मपत्न्या लक्ष्मीनामधीयायाः सककुटुम्बस्य इन्दुगोत्रोद्भवस्य कोण्डरनामधीयस्य धर्मपत्न्या शेरनामधीयायाः सककुटुम्बस्य पुच्छकरगोत्रोद्भवस्य राजेशकुमारनामधीयस्य धर्मपत्न्या नवलीनामधीयायाः सककुटुम्बस्य यादवगोत्रोद्भवस्य वंशीधरनामधीयस्य धर्मपत्न्या अनितानामधीयायाः सककुटुम्बस्य उपकुलगोत्रोद्भवस्य रामनामधीयस्य धर्मपत्न्या सरितानामधीयायाः सककुटुम्बस्य वसुरुगोत्रोद्भवस्य लक्ष्मीनरसिंहनामधीयस्य धर्मपत्न्या पद्मावतीनामधीयायाः सककुटुम्बस्य भृगुमहर्षिगोत्रोद्भवस्य शिवकृष्णमोहननामधीयस्य सौजन्यानामधीयायाः सककुटुम्बस्य तोडकरगोत्रोद्भवस्य वेणुगोपालनामधीयस्य धर्मपत्न्या प्रियङ्कानामधीयायाः सककुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्रवणकुमारनामधीयस्य धर्मपत्न्या सुनितानामधीयायाः सककुटुम्बस्य आत्रेयगोत्रोद्भवस्य श्रीनिवासशर्मनामधीयस्य धर्मपत्न्या कल्याणनामधीयायाः सककुटुम्बस्य पुण्यपालगोत्रोद्भवस्य भूमिनामधीयस्य धर्मपत्न्या स्रवन्तीनामधीयायाः सककुटुम्बस्य शिवगोत्रोद्भवस्य सुगन्धनामधीयस्य धर्मपत्न्या अनितानामधीयायाः सककुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य मोहनरावनामधीयस्य धर्मपत्न्या शोभाराजनामधीयायाः सककुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य श्रीनिवासशर्मनामधीयस्य धर्मपत्न्या रमादेवीनामधीयायाः सककुटुम्बस्य काशीमसगोत्रोद्भवस्य वेङ्कटेश्वरनामधीयस्य धर्मपत्न्या सन्तोषिनामधीयायाः सककुटुम्बस्य भिक्षुषगोत्रोद्भवस्य प्रवीणकुमारनामधीयस्य धर्मपत्न्या पूर्णिमानामधीयायाः सककुटुम्बस्य पुनरकशगोत्रोद्भवस्य कृष्णमूर्तिनामधीयस्य धर्मपत्न्या कन्याकुमारीनामधीयायाः सककुटुम्बस्य अक्षयगोत्रोद्भवस्य वीरुनामधीयस्य धर्मपत्न्या समरानामधीयायाः सककुटुम्बस्य मौद्गल्यगोत्रोद्भवस्य सूर्यनारायणशर्मनामधीयस्य धर्मपत्न्या सुब्बलक्ष्मीनामधीयायाः सककुटुम्बस्य अक्षयगोत्रोद्भवस्य सनत्कुमारनामधीयस्य धर्मपत्न्या ज्योत्स्नानामधीयायाः सककुटुम्बस्य अक्षयगोत्रोद्भवस्य प्रवीणनामधीयस्य धर्मपत्न्या नीलनामधीयायाः सककुटुम्बस्य व्यासमहर्षिगोत्रोद्भवस्य वेङ्कटेश्वरनामधीयस्य धर्मपत्न्या रजनामधीयायाः सककुटुम्बस्य हृदयगोत्रोद्भवस्य नागप्रभाकरशास्त्रनामधीयस्य धर्मपत्न्या कवितानामधीयायाः सककुटुम्बस्य कामुकगोत्रोद्भवस्य अशोककृष्णामधीयस्य धर्मपत्न्या कलावतीनामधीयायाः सककुटुम्बस्य वसुरुगोत्रोद्भवस्य सारङ्गपारनामधीयस्य धर्मपत्न्या विजयलक्ष्मीनामधीयायाः सककुटुम्बस्य वेपालगोत्रोद्भवस्य गोवर्धननामधीयस्य धर्मपत्न्या ललितानामधीयायाः सककुटुम्बस्य विपर्लगोत्रोद्भवस्य प्रशान्तरावनामधीयस्य धर्मपत्न्या नवरानामधीयायाः सककुटुम्बस्य विपर्लगोत्रोद्भवस्य प्रज्ञानामधीयस्य धर्मपत्न्या श्वेतनामधीयायाः सककुटुम्बस्य विपर्लगोत्रोद्भवस्य पवित्रनामधीयस्य धर्मपत्न्या अर्पितानामधीयायाः सककुटुम्बस्य गोत्रोद्भवस्य अक्षररावनामधीयस्य धर्मपत्न्या श्रीलतानामधीयायाः सककुटुम्बस्य शरगोत्रोद्भवस्य पूर्णचन्द्रनामधीयस्य धर्मपत्न्या श्रीलानामधीयायाः सककुटुम्बस्य वल्पालगोत्रवती विजयलक्ष्मीनामधीयवती सककुटुम्बस्य भगवानगोत्रोद्भवस्य गणपतिनामधीयस्य धर्मपत्न्या पद्मजानामधीयायाः सककुटुम्बस्य काश्यपगोत्रोद्भवस्य प्रकाशनामधीयस्य धर्मपत्न्या सुधानामधीयायाः सककुटुम्बस्य परिवारगोत्रोद्भवस्य रामगुरुनामधीयस्य धर्मपत्न्या सुजातानामधीयायाः सककुटुम्बस्य लोहितगोत्रोद्भवस्य शरच्चन्द्रनामधीयस्य धर्मपत्न्या हर्षदानामधीयायाः सककुटुम्बस्य काश्यपगोत्रोद्भवस्य प्रवेशपालनामधीयस्य धर्मपत्न्या सप्तनामधीयायाः सककुटुम्बस्य कुकुमगोत्रोद्भवस्य धनञ्जयनामधीयस्य धर्मपत्न्या स्वर्णतानामधीयायाः सककुटुम्बस्य चतुर्गोत्रोद्भवस्य वीरवेङ्कटसत्यनारायणामधीयस्य धर्मपत्न्या वेङ्कटपालनामधीयायाः सककुटुम्बस्य क्षेमस्थैर्यधैर्यविजयायुवारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधा फलपुरुषार्थसिद्ध्यर्थं श्रुतिस्मृतिपुराणोक्तफलसिद्ध्यर्थं भक्तिज्ञानवेदान्तसिद्ध्यर्थं श्रीविरूपाक्षस्वामिदेवता अनुग्रहप्रसादसिद्ध्यर्थं श्रीपरमेश्वरोद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं लघुन्यासपूर्वकवितवाराभिषेचनं च करिष्ये तदङ्गा
करिष्ये कलशं गन्धपुष्पाक्षरैरभ्यस्य सहस्रमुखे विष्णुग्रन्थे रुद्रसमाश्रितः मूले रुद्रस्थितो ब्रह्मा मध्ये मातृणास्तदाः वृक्षोद्धाराः सर्वे सप्तद्वीपावसुन्धरा दिग्विजये दोधे यजुर्वेदः सामवेदोऽत्यसर्वणः अंगैश्वरीः सर्वे कलशानुसमाश्रिताः ओम आगते सुधाविदेवयस्ये मुखे यज्ञेश्वरधरे आपो वायुधरं विश्वाभूतां न्याप प्राणावाः पशवाः नमावो प्रथमास्त्रमावो निरालावस्त्रावश्चन्दास्यावोज्योति पुष्यावोजि भोगुष्यावसत्यमा सर्वा देवता आपो भूर्भुवस्वावों गंगे गणेशेव गोदावधस्वरी नर्मदे सिन्धुकावे द्युजनेस्मिन् सन्निहितो आयां दुश्री भवाक्षी विरूपाक्षस्वादेवता अभिषेचनार्थं दुर्लक्षेकारकाः कठोरकया पूजां द्रव्याणि सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य अपवित्रः पवित्रो वा सर्वावस्थान्तरो विवा यस्परेत् पुण्डरीकाक्षं समाज्ञाभ्यन्तरश्रुतिः आदौ विविधेन प्रथमाभ्यर्थं श्रीमहागणाधिपते प्रार्थनां करिष्ये भक्तवन्तु కూడా మనసులో గణపతి నమస్కారం చేసుకోండి ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाः शन्दन्मोदिभिः श्रीधानं श्रीमहागणाधिपतये नमः प्रार्थनानमस्कारां समर्पयामि ओम तथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नेत्रं पञ्चवक्त्रं दशभुजं सर्वाभरणभूषितं नीलग्रीवं श्रजाव्यर्थं नागं यज्ञोपीतं नागाभरणभूषितं व्याघ्रचर्मोत्तरीयकं कमण्डलवक्षसूत्रधर्मभयवरकर्मं शूलहस्तं चरन्तं कापिलजण्डकं शिखां उद्योतधारणं वृषस्कन्धसमारूढ देहादधारणम् अमृतेन ब्रह्मस्कं दिव्यभोगसमवेदं दीप्तिविलासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापकमीशानमृतं वैश्वरूपिणम् अथादेवरास्थानये प्रजने ब्रह्माश्वरो आर्यो कृष्णस्तिश्रो हस्तयो हस्तिश्रो वाक्वोजस्तिश्रो जठरे अग्निस्तिश्रो हृदये शिवस्तिश्रो कण्ठे रसरस्तिष्ठन्तो वक्त्रे सरस्तिश्रो नासिकयोर्वायुस्तिश्रो नयनयो चन्द्रादित्योदिश्चेतां कण्ठयो रश्मदिश्चेतां लाने रुद्रास्तिष्ठन्तो मूर्ध्न्यादित्यास्तिष्ठन्तो त्रिजमहादेवस्तिश्रो शिखायां मागेवस्तिश्रो पृष्ठे विनागेश्वरो प्रदर्शोदिश्वरो पार्श्वयो श्वासन्द्रोदिश्चेतां सर्वदोवायुस्तिश्रो सर्वपीठ्वानामाला पुरुषास्तिष्ठन्तो सर्वेश्वरी सर्वादेवता यथास्थानतिष्ठन्तो मां रक्षन्तु मम कुटुम्बं रक्षन्तु मम यजमानं रक्षन्तु ओम अग्निर्वे राजसिद्धः आघृतये कृतयम्मयि अहमृते कृतयम्ब्रह्मणि वायुमे प्राणेभ्यः रामोहये कृतयम्मयि अहमृते कृतयम्ब्रह्मणि सूर्यो मे चक्षुषिद्धः चक्षुरहृतये कृतयम्मयि अहमृते कृतयम्ब्रह्मणि चन्द्रमा मे वरदसिद्धः अनोहृतये कृतयम्मयि अहमृते कृतयम्ब्रह्मणि इन्द्रो मे वरेषिद्धः अलगुंहृतये कृतयम्मयि अहमृते कृतयम्ब्रह्मणि आपो मे रेतसिद्धः वेदोहृतये कृतयम्मयि अहमृते ब्रह्मणे पृथ्वी मे शरीरेष्टा शरीरगुंहृतये कृतयम्मयि अहमृते अमृतं ब्रह्मणि ओषधवस्पतयो मे लोमसस्थिताः लोमाहृतये कृतयम्मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रगुंहृतये कृतयम्मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्निष्ठितः मूर्धाहृतये कृतयम्मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यो स्थितः मन्यहृतये कृतयम्मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनिष्ठितः आत्माहृतये कृतयम्मयि अहमृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागानादो पुनः प्राणः पुनरागो रमागानादो वैश्वानरो रश्मिभिर्नाधानः अन्तस्तिष्ठत्पुत्रस्य गोपाः एवं विधालिङ्गालिङ्गाधिवृत्या एवं आत्मादित्यवत्याराधयेयुम् आराधयो वृषीष्टुं शुद्धेर्देवासुरादिभिः आराधय भक्त्यातां मार्गहाणमहीश्वरः स्वामिन् सर्वगङ्गाभयावत् पूजामहार्घं तावत् कम्बलीभावेन लिङ्गेश्वरलिङ्गो आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकण्ठितो भव प्रभेदप्रभेदा ओम तयं प्रवेदामहे सुगन्धं पुष्पवर्धनं गुरुवारकमगन्धानां रुद्रोर्मुक्षेमान्ताहारो श्रीविरूपाक्षस्वामिने नमः ध्यायामि ओम सद्यो जातं प्रत्यङ्ग्यो जाताय वै नमो नमः पादयोः पाद्यं समर्पयामि भवे भवेनादि भवे भवस्माम् हस्तयोः अर्घ्यं समर्पयामि भगवद्भवाय नमः मुखे आचमनीयं समर्पयामि वामदेवाय नमः स्नानं शंभवे नमः ओम नमः शंभवे नमः नमः शंकराय नमः शिवाय शिवराय च श्री विरूपाक्षस्वामिने नमः नामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः भवेदं समर्पयामि रुद्राय नमः भस्मविलेपनं समर्पयामि कालाय नमः गन्धं समर्पयामि
कलविकरणाय नमः अक्षरान् समर्पयामि कलविकरणाय नमः पुष्पं समर्पयामि वराय नमः श्रीविरूपाक्षस्वामिने नमः धूमाघ्रापयामि फलप्रदाय नमः दीपं दर्शयामि सर्वभूतधनाय नमः नैवेद्यं गायत्र्याभिः प्रोक्ष्य अदन्वाह्येन प्रयुञ्जातं नमस्तमोपस्तमसि ॐ प्राणाय स्वाहा प्राणाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा समानाय स्वाहा मध्ये पानीयं समर्पयामि मनोन्मनाय नमः ताम्बूलं समर्पयामि मङ्गलनीराजनम् ॐ हिरण्यपात्रं मधोः पूर्णं ददाति मनुज्ञो भावीति एकः ब्रह्मणोपहरति एकदैव यजमानः यत्तेजो ददाति श्रीविरूपाक्षस्वामी महानीराजनं दर्शयामि नीराजनानन्तरम् आचमनीयं समर्पयामि नमस्करोमि भोलाशङ्कर भगवान् की ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सुवर्णदेवी मन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिण नमस्कारान् समर्पयामि भवन्ते मन्त्रप्रयामि शरवन्ते मन्त्रप्रयामि ईशान्ते मन्त्रप्रयामि वसुरन्ते मन्त्रप्रयामि उग्रन्ते मन्त्रप्रयामि उग्रन्ते मन्त्रप्रयामि धीमन्ते मन्त्रप्रयामि महान्ते मन्त्रप्रयामि भवस्य देवस्य वक्यन्त्रप्रयामि शरवस्य देवस्य वक्यन्त्रप्रयामि ईशानस्य देवस्य मन्त्रप्रयामि वसुदेवस्य वक्यन्त्रप्रयामि उग्रस्य देवस्य मन्त्रप्रयामि उग्रस्य देवस्य मन्त्रप्रयामि धीमस्य देवस्य वक्यन्त्रप्रयामि महादेवस्य मन्त्रप्रयामि ओम घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानस्तर्वविद्यानाम् ईश्वरस्तर्वभूतानां ब्रह्मा शिवो मे अस्तु सदा शिवो అందరూ కూడా మనసులో నమశివాయ అని అనుకుంటూ ఉండండి ఓం ఆషాస్తే నిజమానోహో ఆయురాషాస్తే శుక్రయాస్తమాషాస్తే ప్రజాపస్యామాషాస్తే ఉత్తరాం దేవ యజ్ఞామాషాస్తే భోజో విశ్రమాషాస్తే దివ్యం ధామాషాస్తే విష్ణం విజమాషాస్తే యదనేన హవిషాషాస్తే తదస్యాదధ్యాలో తస్మై దేవానందాం తదగ్రదేవో దేవేభ్యో వదే యవకే రామజాః ఇష్టంచ వీరంచ ఉభయజనోద్యావ ప్రియ బ్రహ్మస్మారాం ఏకదేవాస్యేచ్చ నమో దేవేభ్యః ఉత్తరదర్శనీశ్వరాయ నమః శివనిగమార్యం విసృజ్య రామ నమః శివాయ వీం నమః శివాయ అథ పంచామృత స్నానం स्वसमेजते विश्वतस्सोमवृष्टयं भवाभाजस्य संगते श्री भवानी शंकरस्वामी नमः श्री विरूपाक्षस्वामी नमः क्षीरेणस्नपयामि ॐ अधिग्रामत्नोकाविष्णोरश्वस्य भाजिनः सुरभिनो मुखाकरत्नः आयुगुंशिदानजलो श्री विरूपाक्षस्वामिने नमः दध्नास्नपयामि ओम शुक्रमधिज्योतिरधिदेवो वस्मदितोत्पुनात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः श्रीविरूपाक्षस्वामिने नमः आस्येन स्नपयामि ओम मधुवादान्तायते मधुक्षरं नृसिंहः माघ्रीन सङ्कोषधीः मधुरक्तमधोषधमधुमत्पाप्यभगुम्रजः मधुद्योरस्त्रपिला मधुमान्नो वनस्पतिर्मधुमागुं अस्तसूर्यः माध्वीर्कामोपमन्त्रः श्रीविरूपाक्षस्वामिने नमः मधुना स्नपयामि ओम स्वादुर्भवस्पदिव्याजन्मने स्वादरिन्द्राय सोहवे जनाम्ने स्वादमित्राय वरणाय वाजवे बृहस्पतये मधुमागुं अराध्या श्रीविरूपाक्षस्वामिने नमः सर्करया स्नपयामि ओम आभोरिष्ठान योगमस्तान ऊर्जेन नादरा महेरणाय रक्षसे योगशिवरमोरहस्तस्य मारय देहनः उषगीर्मादरः अस्मारं नमाम भोजस्य क्षयाय जलमथा आपो जनयथा जनः ओम गन्धद्वारान्दुराधर्षानित्यपुष्टाङ्गरीषीं
ईश्वरीगुं सर्वभूतानां तामिहो वह्वये श्रियम् अप्सरस्त्वयो गन्धो गन्धर्वेषु जयत्यशः दैवो यो मानुषो गन्धस्तमा गन्धस्वरभिर्यशताम् श्रीविरूपाक्षस्वामिने नमः गन्धोरकेन स्नपयामि अक्षतोरकम् ॐ आजने देवराजने पूर्वारोहं पुष्पीः तदाष्टमुण्डलीकाशमुद्रस्य गृहाय मे श्रीविरूपाक्षस्वामिने नमः अक्षतोरकेन स्नपयामि पुष्पोरकम् ॐ यो वां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावान् पुष्पवान् प्रजावान् पशुमान् भवति श्रीविरूपाक्षस्वामिने नमः पुष्पोरकेण स्नपयामि भस्मोदकम् ॐ मानस्तोके जनयेमान आयुष्मानो गोषुमानोष्टेषुरीशः वीरान् मानोत्रभामितोपधेरविष्णुन्दो नमसा विधेयते त्रयायुधं पश्चिमस्य त्रयायुधं यद्देवानां त्रियायुधं तन्मे अस्तु त्रियायुधं श्रीविरूपाक्षस्वामिने नमः भस्मोदकेन स्नपयामि रुद्राक्षरोदकम् ॐ त्र्यम्बकं विरामहे सुगन्धिं पुष्टिवर्धनम् गुरुवारकमिव बन्धनान् मृत्योर्मुक्षेयमापदारो श्रीविरूपाक्षस्वामिने नमः रुद्राक्षरोदकेन स्नपयामि ॐ तत्सुवर्णकं हिरण्यमभवदो तत्सुवर्णस्य हिरण्यस्य जन्म य एवं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति श्रीविरूपाक्षस्वामिने नमः सुवर्णोदकेन स्नपयामि अथमलापकर्षस्नानम् ॐ आभोहिष्ठामयोगुपस्तान ऊर्जेर्धानना महेरणाय चक्षुषे योगश्रमोरहस्तस्य भारतदेहनः उददीर्घमादरः तस्मारङ्गमामवो यस्य क्षयादयतः आपो जलयथा जनः श्रीविरूपाक्षस्वामिने नमः मलापकर्षस्नानं समर्पयामि ॐ अस्ति श्रीरुद्राध्यायकृष्णमहामन्त्रस्य अघोरऋषि अनुष्ठुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसामादित्यः परमपुरुषः स एष देवरुद्रो देवनमष्टकायागुम् एकरुद्राभिषेचने नियोगः एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्कजः सप्तानुष्टुभः देयगत्यौ परमेश्वरुषि श्रीसाम्बसदाशिवप्रसाद्यर्थे जपे नियोगः ॐ अग्निहोत्राग्निकृष्णाभ्यां नमः ॐ दर्शवर्णमासाग्निदर्शनेभ्यां नमः ॐ चातुर्मास्याग्निमध्यमाभ्यां नमः ॐ निरूढपशुबन्धाग्निरागाभ्यां नमः ॐ ज्योतिष्ठोमाग्ने कृष्णकाभ्यां नमः ॐ सर्वकर्माग्ने कर्णकपुष्णाभ्यां नमः ॐ अग्निहोत्राग्निहोत्रजाय नमः ॐ दर्शवर्णमासाग्निदर्शने स्वाहा ॐ चातुर्मास्याग्ने शिखायै विषडु ॐ निरूढपशुबन्धाग्ने कवचाय ॐ ज्योतिष्ठोमाग्ने प्रजाय भोषडु ॐ सर्वकर्माग्ने अस्त्राय भडु भूर्भुवस्वरोमयि बन्धाध्यानम् आपादानभस्तां तमोर्ब्रह्माणमाविष्पद्यो विस्फाण्डलिङ्गमोलिदसत्पूर्णेन्दुवान्तामृतैः हस्तोकामृतमेकवीशमनिशं रुद्रावाकां जवन् ध्याये दीक्षितसिद्धये द्रववरं विप्लोभिञ्चेक्षमं ब्रह्माण्डव्याप्तदेहाभसदेहमद्राभासमानाभुजङ्गैः कण्ठे कालाः कवर्गाः कलतिशिशिखराः चन्द्रकोदण्डहस्ताः रक्ष्या रुद्राक्षमाला स्थूललितरोषशाम्भवामूर्तिभेदाः रुद्राश्रीरुद्रसोक्तः प्रकटितविभवानः प्रयच्छन्त सौख्यम् ॐ सञ्चमे ज्येष्ठमे प्रजञ्चमे कामश्चमे सोमधश्चमे भद्रञ्चमे श्रेयश्चमे वस्यश्चमे यशश्चमे भगश्चमे द्रवञ्चमे हिंकारमे दत्तारमे क्षेमश्चमे युधिश्चमे विष्णञ्चमे महश्चमे धर्मिश्चमे ज्ञापञ्चमे दोश्चमे प्रधोश्चमे सीरञ्चमे लयश्चमे वदञ्चमे यक्षञ्चमे नामयच्छमे देवाश्चमे दीर्घायुक्तञ्चमे मित्रञ्चमे अभयञ्चमे सुगञ्चमे श्रीरञ्चमे दोषाञ्चमे सुगञ्चमे ॐ शान्ति श्रीविरूपाक्षस्वामिने नमः ध्यायामि सत्यो धातमृत्यहत्यो धातारवे नमो नमः पादयोः पाद्यमर्पयामि भवे भवेनाद्भवे भवस्वाम् हस्तयोः अर्घ्यं समर्पयामि भगवद्भवाय नमः मुखे आचमनीयं समर्पयामि वामदेवाय नमः स्नानं शम्भवे नमः ॐ आभोहिष्ठामयोगुपस्तान ऊर्जेर्धानना महेरणाय चक्षुषे योगशिवरमोरहस्तस्य भारतदेहनः उषदीर्घमादरः तस्मारङ्गमामवो यस्य क्षयादयर्वथा आपो जनयथा जनः हिरण्यवर्णाभृजयत्माभगायभृजालः कशिमोयास्कन्द्रः अग्नीयागर्भं दधेरूपास्तानः अवश्यग्रस्तो न भवन्तु या साकुम्राजावरणोयान् मध्ये सत्यां हृदे अवश्यं जनानां मधुश्चरश्चरजोयाः पाण्डकास्तानः आवश्यग्रस्तो न भवन्तु यासां देवाभिर्गण्वन्ति भक्षय्या अन्तरिक्षे प्रबुधा भवन्ति याः पृथिवीं पयसों दन्ति शुक्रास्तानः आवश्यग्रस्तो न भवन्तु शिवेन मा चक्षुषा पश्यताम शिवया कलुगोमस्पृशतत्वजन्मे सर्वागुम् अग्नेगुं रक्षुषरो हृदे गोमयिवच्चो बलमो योनिधत्ता ॐ नमो भगवते रुद्राय
शम्भवे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवपुतो दृषभे नमः नमस्ते अस्तु सुन्दरे बाहुभ्यामुदते नमः या देहिष्ठिवतमा शिवं बभूवदे धनः शिवा च रव्या यातवदजानो रुद्ररुणया या ते रुद्रशिवा तरोरघोरामा प्रकाशिनी तया अस्मद्भाषन्तमया गिरिशन्ताभिनाकशीः यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तरे शिवां गिरिप्रदां कुरुमाहि पुंसेः पुरुषं जगतो शिवे रवजसात्मा गिरिशाक्षावदामसि यथा नस्तर्वविद्यगतयक्ष्मकुं सुमनासत् मध्यभोजदति वक्ता प्रथमो दैत्योऽभिषक् अनेकस्तुतर्वान् बिम्बयत् सर्वाश्च जातधान्यः असौ यस्ताम्रो अरुणबुधबभ्रस्तु मङ्गलः ये चेमागुं रुद्राभिरो दक्षिणास्तहस्रशो वै शाकुं हेडनीमहे असौ यो वसर्पजलेन ग्रीवो विरोहितः उदैनं गोपामसन्दर्शन्दरहार्यः उदैनं विश्वाभूतान्तदृष्टो प्रलयाजनः नमोऽस्त्वनीयग्रीवाय सहस्राक्षाय वीढुषे अथो ये अस्य सत्त्वाभों तेभ्यो करण्डमः प्रमुञ्च तन्मनस्मभयोरात्मयोत्स्यां याश्च देहस्मशवः परादा भगवो मम अवरत्यसमस्त्वं सहस्राक्षशतेषु ते निहेतिभिर्यानां महाशिवोरस्वमना भव इत्यन्तरः प्रवर्तिनविषयोगानभागमुता अनेशन्नस्येषव आभरस्य शङ्कतिः याते हेतुर्मेषुष्टमहस्ते बभूव देधवो तयास्मान् विश्वरस्मयक्ष्मया परिभुजा नमस्ते अस्मा